अथ श्रीराघवेन्द्रस्तुतिः ॐ श्रीपूर्णबोधगुरुतीर्थपयोऽब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ती पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु तत्त्व जीवेशभेदगुणपूर्तिजगत्सु सत्त्व नीचोच्चभावमुखनक्रगणैः समेता वाग्देवता सरिदमुं विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वयभक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रक्षमा सुरेन्द्रोवतु श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात् भव्यस्वरूपो भवदुःखतोलसङ्घाग्निचर्य सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयसुरनदी मुख्यापगा सादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रयनाशनो भुवि महावन्ध्या महा श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनं दुरितकाननदावभूतं सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भयापहः ज्ञानभक्तिसुपुत्रार्युर् यश्रीःपुण्यवर्धनः प्रतिवादि गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दया दाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौण्ठ्यमुखा ये चेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यम् इष्टार्थास्युर्नसंशयः हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये ये नित्यं प्रार्थनां यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमतदुग्धाब्दिचन्द्रोवतु सदा नघः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणं करोमि तव सिद्धस्य वृन्दावनगतं जलं शिरसाधारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थं नमस्कारं करोम्यहं तव सङ्कीर्तनं वेद शास्त्रार्थज्ञानसिद्धये సంసారే క్షయసాగరే ప్రకృతితో గాథే సదా దుస్తరే జలగ్రహైరనుపమే దుస్త సర్వ్య జలగ్రహైరనుపే కామాదిభంగాకూ నా విభ్రమదుర్భ్రమే మితభయస్తోమాదిఫినోత్కట దుఃఖోత్కృష్ట విషే సముద్ధరగురో మామగ్న రూపం సదా రాఘవేంద్ర స్తోత్రం యః భక్తి పూర్వకం तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिः स्यात् एडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितं तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्यः पङ्गुः कञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात्प्रदक्षिणनमस्कृती स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादि पीडा तस्य न जायते एतत्स्तोत्रं समुच्चार्य गुरुवृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्रुवं परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनं सर्वाभीष्टार्थसिद्धिः स्यात् नात्रकार्याविचारणा राजचोरमहाव्याघ्रसर्पनक्रादिपीडनं न जायते स्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वस्मरन् यः पठेत् स्तोत्रं दिव्यमिदं सदा न हि भवेत् तस्याशुभं किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयास्तोत्र हि इति श्रीराघवेन्द्राय गुरुराजप्रसादतः कृतं स्तोत्रमिदं दिव्यम् श्रीमद्भिर्ह्यप्पणाभिदैः इति श्री अपणाचार्यविरचिता राघवेन्द्रस्तुतिः समाप्ता